श्रीसौन्दर्यलहरी श्लोकम्स् लेवेन् टु फिफ़्टीन् चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोगो नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाश्रत्रिवलय त्रिरेखाभिः सार्धं तव चरणकोणाः परिणताः त्वदीयं सौन्दर्यं तु हि न गिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि प्रभृतयः यदा लोकौत्सुक्यात् अमरललना यान्ति मनसा तपोभिर्दुष्प्रापमपि दुष्प्रापमपि गिरिशसायुज्यपदवीं नरं वर्षीयांसं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणीबन्धाः कुचकलशविश्रस्तसिचया हठात् त्रुट्यत्काञ्च्यः विगलितदुकूला हुवतयः क्षितौषट्पञ्चाशत् द्विसमधिकपञ्चाशदुदके हुताशे द्वाषष्टिः चतुरधिकपञ्चाशधनिले दिवि द्विषट्त्रिंशत् मनसि च चतुष्षष्टिरिति ये मयूखास्तेषामप्युपरि तव पादाम्बुजयुगम् शरज्योत्स्नाशुद्धां शशियुतजटाजूटमकुटाम् स्फटिकघटिका पुस्तककरां सकृत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरिमधुरी फणितयः